ॐ श्रीगणेशाय नमः। ॐ श्री दुर्गादेव्यै नमः। ॐ नमश्चण्डिकायै। ॐ श्री दुर्गायै नमः। ॐ अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः विनियोगः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दाशक्तिः, रक्तदन्तिका बीजम्, अग्निस्तत्त्वं, ऋग्वेदः स्वरूपं। श्री महाकाली प्रीत्यर्थे प्रथमचरित्रपाठे विनियोगः। ध्यानम्। ॐ खड्गं चक्रगदेषु चापपरिघाञ्छूलम्बुशुण्डीं शिरः, शङ्खं सन्ददतीं करैस्त्रिनयनां, सर्वाङ्गभूषावृतां, नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिका। ॐ खड्गं चक्रगदेषु चापपरिघाञ्छूलम्बुशुण्डीं शिरः, शङ्खं सन्ददतीं करैस्त्रिनयनां, सर्वाङ्गभूषावृतां, नीलास्माद्युतिपास्य पाददशकां सेवे महाकालिकां। यामस्तौस्तपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। सावर्णिसूर्यतनयो यो मनुः कथ्यतेष्टमः, निशामय तदुत्पत्तिं विस्तरात् गदतो मम, महामायानुभावेन यथा मन्वन्तराधिपः। स बभूव महाभागः सावर्णिस्तनयो रवेः, स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः। सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले, तस्य पालयतः सम्यक् प्रजापौत्राणि वौरसान्। बभूवो शत्रवो भूपाः कोलाविध्वंसिनस्तदा, तस्य तैरभवद्युद्धम् अतिप्रबलदण्डिनः, नूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः। ततः स्वपुरमायातो निजदेशाधिपोऽभवत्, आक्रान्तः स महाभागास्तैस्तदा प्रबलारिभिः, अमात्यैर्बलभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः। कोशो बलं चापहृतं तत्रापि स्वपुरे ततः, ततो मृगयव्याजेन हृतस्वाम्यः स भूपतिः, एकाकी हयमारुह्य जगाम गहनं वनं। स तत्राश्रमवद्राक्षीत् द्विजवर्यस्य मेधसः, प्रशान्ता स्वापदाकीर्णं मुनिशिष्योपशोभितम्। तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः, इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे। सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः, मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत्, मद्भृत्यैस्तैरसद्भृत्यैः धर्मतः पाल्यते न वा। न जाने स प्रधानो मे शूरहस्ति सदा मदः, मम वैरीव संयातः कान् भोगानुपलप्स्यते। ये ममानुगता नित्यं प्रसाद धनभोजनैः, अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम्, असम्यग्व्यवशीलैस्तैः कुर्वद्भिः सततं व्ययम्। सञ्चितः सोत्तिदुःखेन क्षयं कोशो गमिष्यते, एतच्चान्यच्च सततं चिन्तयामास पार्थिवः। तत्र विप्राश्रमाभ्यासे
वैश्यमेकं ददर्शसः सपृष्टेस्तेन कस्त्वम्भो हेतुश्चागमनेऽत्र कः सचोका इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपते प्रणयोदितं प्रत्युवाच स तं वैश्य प्रश्रयावनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारे निरस्तश्च धनलोभात् साधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेत्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नुक्तेषां गृहे क्षेमम् अक्षेमं किन्नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सुताः राजोवाच ये निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहम् अनुबध्नाति मानसं वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः ये संत्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते निःश्वासो दुर्मनस्यं च जायते करोमि किं यन्न मनः ते स्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितो विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तूतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथा कश्चित् चक्रतुर्वैश्य पार्थिवौ राजोवाच भगवस्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैः दारे भृत्यैस्तथोञ्जितः स्वजनेन च सन्त्यक्ता तेषु हार्दे तथाप्यते एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूलता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागा याति चैवं पृथक् पृथक् दिवान्धा प्राणिना केचिद् रात्रावन्दास्तथा परे केचिद् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्य तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाच्छावचञ्चुषु कळमोक्षादितान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्र साबेला सासुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किन्न पश्यसे तथापि ममता वर्ते मोहकर्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छते
तया विसृज्यते विश्वं जगदेतच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेः हेतुभूता सनातनी संसारबन्धुहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवान् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विजा यत्प्रभावा च देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्त्वो ब्रह्मविदां वर ऋषिरुवाच नित्यैव सा जगन्मूर्तिः तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्येकार्णवीकृते आस्तिर्यशेषमभजत कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटवौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टाव योगनिद्रां ताम् एकाग्रहृदयस्थितः विबोधनार्थाय हरेः हरिनेत्रः कृतालयं विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोः अतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वं हि वषट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयि तद्धार्यते विश्वं त्वयि तत्सृज्यते जगत् त्वयि तत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगदोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रेः मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीः त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिः त्वं शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिणी बाण कुसुण्डी परिघायुधा सौम्या सौम्यतरस्येषा सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पात्यतियो जगत् सोऽपि निद्रावसं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुशरीरग्रहणम् अहमीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता सा त्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयेतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रवादनार्थाय निहन्तुं मधुकैटभो नेत्रस्या नासिका बाहु हृदये व्यस्ततथो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथः तया मुक्तो जनार्दनः एकार्णवे हि शयना
ततः सत्तदृशे च तौ मधुकैटभौ दुरात्माना अतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः ताव्यप्यतिबलोन्मत्तौ महामायाविमोहितौ उक्तवन्तौ वरस्मत्तो व्रियतामिति केशवं श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वद्याबुभावपि किमन्येन वरेणात्र एतावद्दिं वृत्तिं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्य ताभ्यं गतितो भगवान् कवलेक्षणः आवां जहिनयत्तूर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणस्तं स्तुता स्वयं प्रभावमस्य देव्यास्तु भूय शृणु वदामि ते एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्य देव्यास्तु भूय शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। ॐ श्रीदेव्यार्पणमस्तु श्रीजगदम्बिकार्पणमस्तु।